रक्तामर प्रणतमानिमणि प्रभाणा मुद्योतकं दलितपापतमो वितानं सम्यक् प्रणम्य जिनपादयुगं युगादा बालं वनं भवजले पततां जनानां ये संस्तुते सकले वाङ्मय तत्त्वबोधा दुद्बुद्ध बुद्धिपटुभिः सुरलोकनाथैः स्तोत्रैर्जगत्रतयचित्तहरैरुदारे स्तोष्ये किलाहमपि तं प्रथमं जिनेन्द्रम्। बुद्ध्या विनापि विबुधार्चितपादपीठ स्तोतुं समुद्धतमतिर्विगतृपोऽहम् बालं विहाय जलसंस्थितमिन्दुबिम्ब मन्यक इच्छति जन सहसा गृहीतुं वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमसुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोधत नक्रचक्रं को वा तरितुमलमम्बुनिधिम्भुजाभ्यां सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवर्ते प्रीत्या तं वीर्यमविचार्य मृगो मृगेन्द्रं नाभ्येति किं निजशिशोपरिपालनार्थम् अल्पे श्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरीकुरुते बलान्मां यत्कोकिल किल मधो मधुरं विरोति तच्चामृचारुकलिकानिकरैकहेतु त्वत्संस्तवेन भवसन्ततिसन्निबद्धं पापं क्षणात् क्षयमुपेति शरीरभाजाम् आक्रान्तलोकमलिनीलमशेषमासु सूर्यांशुभिन्नमिव शार्वरमन्धकारम् मतवेति नाथ तव संस्तवनं मयेद मारभ्यते तनुधयापि तव प्रभावात् चेतो हरिष्यति सतां नलिनीदुलेषु मुक्ताफलधृतिमुपैति ननुद्बिन्दु आस्तां तव स्तवनमस्तसमस्तदोषं त्वद्सङ्कथापि जगितां दुरितानि हन्ति दूरे सहस्रकिरणा कुरुते प्रभैव पद्माकरेषु जलजानि विकाशभाञ्जी नात्यद्भुतं भुवनभूषणभूतनाथ भूतैर्गुणैर्भुवि भवन्तमविष्टुवन्त तुल्या भवन्ति भवतो ननु तेन किं वा भूत्याश्रितं यैः समं करोति दृष्ट्वा भवन्तमनिमेषविलोकनीयं नान्यत्र तोषमुपयाति जनस्य चक्षु पीत्वा पया शशिकरद्युतिदुग्धसिन्धो क्षारं जलं जलनिधे हृषितुं कैच्छेत् यैषान्तरागरुचिभिः परिमाणुभिस्त्वं निर्मापिते त्रिभुवनैकललामभूत तावन्त एव खलु ते पयनव पृथिव्यां यत्ते समानमपरं नहि रूपमस्ति वक्त्रं क्वते सुरनरोरगनेत्रहारी निशेषनिर्जितजगत्रीत्योपमानं बिम्बं कलङ्कमलिनं क्व निशाकरसे यद्वासरे भवति पादुपलाशकल्पं सम्पूर्णमण्डलशशाङ्ककलाकलाप शुभ्रागुणास्त्रिभुवनं तोलङ्घयन्ति ये संस्थितास्त्रिजगदीश्वरनाथमेकम्। कस्तान्निवारयति सञ्चरितो यथेष्टम्। चित्रं किमत्र यदि ते त्रिदशाङ्गिनाधि नित्यं मनागपि मनो न विकारमार्गं कल्पान्तकालमरुता चलिताचलेन किं मन्दराद्रिशिखरं चलितं कदाचित्। निर्धूमवर्तिरपवर्जिततैलपूर कृत्स्नं जगत्त्रयमिदं प्रकटीकरोषि गम्यो न जातु मरुतां चलिताचलानां दीपोपरस्य त्वमसि नाथ जगत्प्रकाश। नास्तं कदाचिदुपयासि न राहुगम्य स्पष्टीकरोषि सहसा युगपज्जगन्ति नाम्बोधरोधरनिरुद्धमहाप्रभाव सूर्यातिशाहि महिमा श्रीमुनीन्द्रलोके नित्योदयं दलितमोहमहन्धकारं गम्यं न राहुवदनस्य न वारिदानां विभ्राजते तव मुखाब्जमनल्पकान्ति विद्योतय जगदपूर्वशशाङ्कबिम्बं किं सर्वरीषु शशिना निविवस्वता वा युष्मन्मुखेन्दुदलितेषु तमस्सु नाथ निष्पन्नशालिवनशालिनि जीवलोके कार्यं किये जलधरैर्जलभारनम्रे ज्ञानं यथा त्वविभाति कृतावकाशं नैवं तथा हरिहरादिषु नायकेषु तेजस्फुरन्मनिषु याति यथा महत्त्वं नैवं तु काचिशकले किरणाकुलेऽपि। मन्ये वरं हरिहरा दय एव दृष्टा दृष्टेषु येषु हृदयं त्वयि तोषमेति किं वीक्षितेन भवता भुवि येन नान्य कश्चिन्मनोहरति नाथ भवान्तरेऽपि। इष्टिनां शतानि शतशो जनयन्ति पुत्रान् नान्यासुतं त्वदुपमं जननी प्रसूता सर्वादिशो ददति भानि सहस्ररश्मिं प्राचेव दिग्जनयन्ति स्फुरदंशुजालं त्वामामनन्ति मुनये परमं पुमांसु मादित्यवर्णममलं तमसे प्रस्तात् त्वामेव सम्यगुपलभ्य जयन्ति मृत्युं नान्य शिव शिवपदस्य मुनीन्द्रपन्था त्वामावयं विभुमचिन्त्यमसङ्ख्यमाध्यं ब्रह्मानमीश्वरमनन्तमनङ्गकेतुं योगीश्वरं विदितयोगमनेकमेकं ज्ञानस्वरूपममलं प्रवदन्ति सन्त बुद्धस्तमेव विबुधाचितबुद्धिबोधात् त्वं शङ्करोषि भुवनत्रयशङ्करत्वात् धातासि धीरशिवमार्गविधेर्विधानात् व्यक्तं त्वमेव भगवन् पुरुषोत्तमोऽसि। तोभ्यं नमस्त्रिभुवनार्तिहराय नाथ तोभ्यं नमः क्षितितलामलभूषणाय तोभ्यं नमः श्रीजगते परमेश्वराय तुभ्यं नमो जिनभवो ददिशोषणाय। को विस्मयोऽत्र यदि न गुणैर्शेष त्वं संश्रितो निर्वकाशतया मुनीश दौषेरुपात विविधाश्रयजातगर्वे स्वप्नान्तरेऽपि न कदाचिदपेक्षितोषि। उच्चैरशोकतरुसंश्रितमुन्मयूख मा भाति रूपममलं भवतो नितान्तम्। स्पष्टोलसत्किरणमस्ततमोवितानं बिम्बं रवेरिव पयोधरपार्श्ववर्ती। सिंहासने मणिमयूखशिखाविचित्रे विभ्राजते तव वपुकनकावदातं बिम्बं वियद्विलसदंशुलतावितानं तुङ्गोदयादृशिरशिवसहस्ररश्मिं कुन्दावदात चलचामरचारुशोभं विभ्राजते तव वपुकलधोतकान्तं। उद्धच्च शाङ्कशुचिनिर्जरवारिधार मोच्चैस्तटं शूरगिरेरिव शान्तकुम्भम् छत्रत्रयं तव विभाति शशाङ्ककान्त मुच्चैस्थितं स्थगितभानुकरप्रतापं मुक्ताफलप्रकरजालबिभ्रद्शोभं प्रेख्यापय त्रिजगते परमेश्वर त्वं गम्भीरताररवपूरितदिग्विभाग क्षत्रैलोक्यलोक्यशुभसङ्गमभूतिदक्ष सधर्मराज जय घोषण घोष केसन् खेदुन्दुभिध्रुवनतीतयशस्प्रवादी मन्दारसुन्दर नमेरु सुपारिजात सन्तानकादिकुसुमोत्करवृष्टिरुद्धा गन्धोदबिन्दुशुभमन्दमरुत्प्रपाता दिव्यादिव पतिति ते वचसां तथैवा शुम्भत्प्रभावल्यभूरिविभाभिभोस्ते लोक्त्रे द्युतिमतां धृतिमाक्षिपन्ति क्रोधद्दिवाकरनिरन्तरभूरिसङ्ख्या दीप्त्या जयत्तयपि निशामपि सोम सौम्यां स्वर्गापवर्गगममार्गविमार्गणेश्च स्वधर्मतत्त्वकथनैकपटु स्त्रीलोक्या दिव्ये ध्वनिर्भवति ते विशदार्थ सर्व भाषा स्वभावपरिणामगुणैर्प्रयोज्य। ओनिन्द्र हेम नवपङ्कजपुञ्जकान्ति पर्युलसन्नखमयूखशिखाभिरामो पादोपदानि तव यत्र जिनेन्द्र दत्त पद्मानि तत्र विबुधा परिकल्पयन्ति। इत्थं यथा तव विभूतिर्भुजिनेन्द्रं धर्मोपदेशनविधौ न तथा परस्य यादृक्प्रभादिनकृत प्रहतान्धकारा तादृक्कुतो ग्रहगणस्य विकाशिनोऽपि षच्चोतनमदविलविलोलकपोलमूल मत्ते भ्रमद्भ्रमरनादविवृद्धकोपम् ऐरावताभमिभमुद्धतमापतन्तं दृष्ट्वा भयं भवति नो भवदाश्रितानां भिन्नेभकुम्भगलदुज्ज्वलशोणिताक्त मुक्ताफलप्रकरभूषितभूमिभाग बद्धे क्रमे क्रमगतं हरिणाधिपोऽपि नाक्रामति करम्युगा चलसंश्रितं ते कल्पान्तकालपवनोद्धतवह्निकल्पं दावानलं ज्वलितमुज्ज्वलमुत्स्फुलिङ्गं विश्वं जिगत्सुमिव सम्मुखमापतन्तं त्वनामकीर्तनजलं समयत्तशेषं रक्तेक्षणं समदकोकिलकण्ठनीलं क्रोधोद्धतं फणिनमुत्फणमापतन्तं आक्रामति करं युगेन निरस्तशङ्कस्त्वनाम नागदमनि हृदयसस्पंस। वल्गे तुरं गज गरजित भीमनाद। माजो बलं बलवतामपि भूपतीनाम् उद्दद्दिवाकरमयोखशिखापविद्धम्। त्वत्कीर्तनातम इवा शुभिदामुपैति। कुन्ताग्रह बिनगज शोणितवारिवाह वेगावतारतरणातुरयुद्धभीमे। युद्धे जयं विजितदुर्जय जेयपक्षास् त्वत्पादपङ्कजवना शयिनो लभन्ते। अम्भोनिधो शोभितभीषण नक्रचक्र पाठेन पीठभयदोल्बणवाड्वाग्नो। रङ्गतरं शिखरस्थितयानि पात्रास् त्रासं विहाय भवते स्मरणात् व्रजन्ति। उद्बुध भीष्णजलोदर भारभुग्ना शोच्यां दशामुपगताशच्युतजीविताशा। त्वत्पादपङ्कजरजो मृतदिग्धदेहा मृत्या भवन्ति मकरध्वजतुल्यरूपा। आपादकण्ठमुरुशृङ्खलवेष्टिताङ्गा गाढं बृहनिगडकोटिनिग्रस्तजङ्घा। त्वनाम मन्त्रमनिशं मनुजा स्मृन्ते सङ्घे स्वयं विगतबन्धभया भवन्ति। मत्ते द्विपेन्द्रमृगिराजदवानलाहि सङ्ग्रामवारिधि महोदरबन्धनोऽथम्। तस्याशु नाशमुपयाति भयं धियेव यस्त्वावकं सत्त्वमिमं मतिमानधीते। स्तोत्रं सृजं तव जिनेन्द्रगुणे निबद्धां भक्त्या मया विविधवर्णविचित्रपुष्पां। धत्ते जनो यैः कण्ठगतामुजस्रं तं मानितुं मवशा समुपैति लक्ष्मी। तं मानितुं मवशा समुपैति लक्ष्मी। भक्तामर प्रणतमौलिमणिप्रभाणा मुद्योतकं दलितपापतमो वितानं। सम्यक् प्रणम्य जिनपादयुगं युगादा बालम्बनं भवजले पततां जनानां। ये संस्तुते सकले वाङ्मयि तत्त्वबोधा दुद्बुद्धिपटुभिः सुरलोकनाथैः। स्तोत्रैर्जगत्त्रितयचित्तहरैरुदारे स्तोष्ये किलाहमपि तं प्रथमं जिनेन्द्रं। स्तोष्ये किलाहमपि तं प्रथमं जिनेन्द्रम्।